ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಇದು ತುಂಬಾ ಅಪರೂಪದ ಹಾಗೂ ಶಕ್ತಿಶಾಲಿ ಮಂಗಳವಾರ. ಏಕೆಂದರೆ ಇವತ್ತು ಮಂಗಳವಾರದ ದಿನ ತುಂಬಾ ಅಪರೂಪಕ್ಕೆ ವ್ಯಾಘಾತ ಯೋಗ ಮತ್ತು ಹರ್ಷಣ ಯೋಗಗಳು ಧನುರ್ಮಾಸದ ಮಂಗಳವಾರದ ದಿನ ಒಟ್ಟಿಗೆ ಬಂದಿವೆ. ಈ ಅಪರೂಪದ ದಿನ ನಾವು ಮಂಗಳದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ. ಈ ಮಂತ್ರವನ್ನು ಸಾಕ್ಷಾತ್ ಬ್ರಹ್ಮದೇವರೇ ಸ್ಕಂದದೇವರಿಗೆ ಹೇಳಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಮತ್ತು ಸಂಜೆ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದರೆ ಅಥವಾ ಜಪಿಸಿದರೆ ಎಲ್ಲ ಜನ್ಮಗಳ ಋಣದಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ, ಕುಜದೋಷ ದೂರವಾಗುತ್ತದೆ, ಕೆಲಸ ಕಾರ್ಯಗಳಲ್ಲಿ ಅಡೆತಡೆಗಳು ಬರುವುದಿಲ್ಲ, ಸಮಸ್ತ ಮಂಗಳ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತವೆ, ಆರೋಗ್ಯ ಭಾಗ್ಯ ದೊರೆಯುತ್ತದೆ, ದುಃಖ ನಾಶವಾಗುತ್ತದೆ ಮತ್ತು ಮಂಗಳದೇವರ ಆಶೀರ್ವಾದ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ಕುಜ ಅನ್ನುವ ಹೆಸರಿನ ಅರ್ಥವನ್ನು ತಿಳಿದುಕೊಳ್ಳೋಣ. ಕುಜ ಅನ್ನುವ ಹೆಸರಿನಲ್ಲಿ ಎರಡು ಅಕ್ಷರಗಳಿವೆ, ಕು ಮತ್ತು ಜ. ಕು ಅಂದರೆ ಭೂಮಿ ತಾಯಿ ಮತ್ತು ಜ ಅಂದರೆ ಜನಿಸಿದವರು. ಯಾರು ಭೂಮಿ ತಾಯಿಯಿಂದ ಜನಿಸಿದರೋ, ಅಂದರೆ ಯಾರು ಭೂದೇವಿಯ ಪುತ್ರರೋ ಅವರು ಕುಜದೇವರು. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಈಗ ಯಾವ ಮಾಸ ನಡೆಯುತ್ತಿದೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಬಿ, ಪುಷ್ಯ ಮಾಸ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಸಂತೋಷ್ ಲಕ್ಷ್ಮಮ್ಮ. ಸಂತೋಷ್ ಲಕ್ಷ್ಮಮ್ಮ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರ್ಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವ. ಇದರಲ್ಲಿ ಯಾವುದು ಕುಜದೇವರ ಹೆಸರಲ್ಲ? ಎ ಮಂಗಳ, ಬಿ ಅಂಗಾರಕ, ಸಿ ವರುಣ, ಡಿ ಭೂಮಿಪುತ್ರ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಋಣವಿಮೋಚಕ ಅಂಗಾರಕ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳ್ವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಕುಜದೇವಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಆನ್ಲೈನಿಂದ ಅರಶಿನವನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಅರಶಿನವನ್ನು ಖರೀದಿಸಬಹುದು. कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्द ಶ್ರೀ ಕೃಷ್ಣ ಜ್ಯೋತಿಷ್ಯಾಲಯ, ಉಡುಪಿಯ ಪ್ರಖ್ಯಾತ ಜ್ಯೋತಿಷ್ಯ ವಿದ್ವಾಂಸರು ದೈವಜ್ಞ ಶ್ರೀ ವಿದ್ಯಾತೀರ್ಥ ಪ್ರಸನ್ನ ಭಟ್. ನಿಮ್ಮ ಸಮಸ್ಯೆ ಯಾವುದೇ ಇದ್ದರೂ ತುಳುನಾಡಿನ ದೈವಾರಾಧನೆಯಿಂದ ಹಾಗೂ ಶ್ರೀಕೃಷ್ಣ ದೈವಿಕ ಶಕ್ತಿಯಿಂದ ಶಾಶ್ವತ ಪರಿಹಾರ ಮಾಡಿಕೊಡುತ್ತಾರೆ. ಅಂಗಾರಕ ಮಹೀಪುತ್ರ ಭಗವನ್ ಭಕ್ತ ವತ್ಸಲ, ನಮೋಸ್ತು ತೇ ಮಮಾಶೇಷ ಋಣಮಾಶು ವಿಮೋಚಯ. ಓಂ ಶ್ರೀ ಕುಜದೇವಾಯ ನಮಃ. ಅಂಗಾರಕ ಮಹೀಪುತ್ರ ಭಗವನ್ ಭಕ್ತ ವತ್ಸಲ, ನಮೋಸ್ತು ತೇ ಮಮಾಶೇಷ ಋಣಮಾಶು ವಿಮೋಚಯ. ಓಂ ಶ್ರೀ ಕುಜದೇವಾಯ ನಮಃ. ಅಂಗಾರಕ ಮಹೀಪುತ್ರ ಭಗವನ್ ಭಕ್ತ ವತ್ಸಲ, ನಮೋಸ್ತು ತೇ ಮಮಾಶೇಷ ಋಣಮಾಶು ವಿಮೋಚಯ. ಓಂ ಶ್ರೀ ಕುಜದೇವಾಯ ನಮಃ. ಅಂಗಾರಕ ಮಹೀಪುತ್ರ ಭಗವನ್ ಭಕ್ತ ವತ್ಸಲ, ನಮೋಸ್ತು ತೇ ಮಮಾಶೇಷ ಋಣಮಾಶು ವಿಮೋಚಯ. ಓಂ ಶ್ರೀ ಕುಜದೇವಾಯ ನಮಃ. ಅಂಗಾರಕ ಮಹೀಪುತ್ರ ಭಗವನ್ ಭಕ್ತ ವತ್ಸಲ, ನಮೋಸ್ತು ತೇ ಮಮಾಶೇಷ ಋಣಮಾಶು ವಿಮೋಚಯ. ಓಂ ಶ್ರೀ ಕುಜದೇವಾಯ ನಮಃ. ಅಂಗಾರಕ ಮಹೀಪುತ್ರ ಭಗವನ್ ಭಕ್ತ ವತ್ಸಲ, ನಮೋಸ್ತು ತೇ ಮಮಾಶೇಷ ಋಣಮಾಶು ವಿಮೋಚಯ. ಓಂ ಶ್ರೀ ಕುಜದೇವಾಯ ನಮಃ. ಅಂಗಾರಕ ಮಹೀಪುತ್ರ ಭಗವನ್ ಭಕ್ತ ವತ್ಸಲ, ನಮೋಸ್ತು ತೇ ಮಮಾಶೇಷ ಋಣಮಾಶು ವಿಮೋಚಯ. ಓಂ ಶ್ರೀ ಕುಜದೇವಾಯ ನಮಃ. ಅಂಗಾರಕ ಮಹೀಪುತ್ರ ಭಗವನ್ ಭಕ್ತ ವತ್ಸಲ, ನಮೋಸ್ತು ತೇ ಮಮಾಶೇಷ ಋಣಮಾಶು ವಿಮೋಚಯ. ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचया। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचया। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचया। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचया। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचया। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचया। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचया। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचया। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचया। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचया। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचया। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचया। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचया। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचया। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचया। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचया। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचया। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचया। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचया। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः। अङ्गारकमहीपुत्र भगवन् भक्तवत्सला नमोऽस्तु ते ममाशेषऋणमाशु विमोचय। ॐ श्रीकुजदेवाय नमः।